ओं श्री शिवाष्टोत्तरशतनामावली प्रारंभ। ओं शिवाय नमः। ओं महेश्वराय नमः। ओं शंभवे नमः। ओं पिनाकिने नमः। ओं शशिशेखराय नमः। ओं वामदेवाय नमः। ओं विरूपाक्षाय नमः। ओं कपर्दिने नमः। ओं नीललोहिताय नमः। ओं शंकराय नमः। ओं शूलपाणये नमः। ओं खड्वांगिने नमः। ओं विष्णुबल्लवाय नमः। ओं शिपिविष्टाय नमः। ओं अंबिकानाथाय नमः। ओं श्रीकंठाय नमः। ओं भक्तवत्सलाय नमः। ओं भवाय नमः। ओं शर्वाय नमः। ओं त्रिलोकेशाय नमः। ओं शीतिकंठाय नमः। ओं शिवप्रियाय नमः। ओं उग्राय नमः। ओं कपाले नमः। ओं कामारे नमः। ओं अंधकासुरसूदनाय नमः। ओं गंगाधराय नमः। ओं ललाटाक्षाय नमः। ओं कालकालाय नमः। ओं कृपानिधये नमः। ओं भीमाय नमः। ओं प्रशस्ताय नमः। ओं रूपाणीय नमः। ओं जटाधराय नमः। ओं कैलासवासिने नमः। ओं कवचिने नमः। ओं कठोराय नमः। ओं त्रिपुरांतकाय नमः। ओं वृषांकाय नमः। वृषभारूढाय नमः। ओं भस्मोद्धृतविग्रहाय नमः। ओं सामप्रियाय नमः। ओं सर्वमय नमः। ओं स्वरमय नमः। ओं त्रयीमूर्ते नमः। ओं अनीश्वराय नमः। ओं सर्वज्ञाय नमः। ओं परमात्मने नमः। ओं सोमसूर्याग्निलोचनाय नमः। ओं हविषे नमः। ओं यज्ञमयाय नमः। ओं सोमाय नमः। ओं पंचवक्त्राय नमः। ओं सदाशिवाय नमः। ओं विश्वेश्वराय नमः। ओं वीरभद्राय नमः। ओं गणनाथाय नमः। ओं प्रजापते नमः। ओं हिरण्यरतिसे नमः। ओं दुर्गर्षाय नमः। ओं गिरिशाय नमः। ओं गिरिशाय नमः। ओं अनगाय नमः। ओं भुजंगभूषणाय नमः। ओं भार्गाय नमः। ओं गिरिध्वने नमः। ओं गिरिप्रियाय नमः। ओं कृतिवासने नमः। ओं पुरारते नमः। ओं भगवते नमः। ओं प्रमदायुपाय नमः। ओं मृत्युंजयाय नमः। ओं सूक्ष्मतनवे नमः। ओं जगद्व्यापिने नमः। ओं जगद्गुरुभ्यो नमः। ओं व्योमकेशाय नमः। ओं महासेनजनकाय नमः। ओं चारुविक्रमाय नमः। ओं रुद्राय नमः। ओं भूतपते नमः। ओं स्थानवे नमः। ओं अहिर्बुद्ध्याय नमः। ओं दिगंबराय नमः। ओं अष्टमूर्ते नमः। अनेकात्मने नमः। ओं सात्विकाय नमः। ओं शुद्धविग्रहाय नमः। ओं शाश्वताय नमः। ओं कंठपर्शवे नमः। अजाय नमः। ओं पाशविमोचकाय नमः। ओं मृडाय नमः। ओं पशुपतये नमः। ओं देवाय नमः। ओं महादेवाय नमः। ओं अव्याय नमः। ओं हरये नमः। ओं पूषिदन्ताभिदे नमः। ओं अव्यग्राय नमः। ओं दक्षाध्वरहराय नमः। ओं हराय नमः। ओं भगनेत्रविदे नमः। ओं अव्यक्ताय नमः। ओं सहस्राक्षाय नमः। ओं सहस्रपादे नमः। ओं अपवर्गप्रदाय नमः। अनंताय नमः नमः। ओं तारकाय नमः। ओं परमेश्वराय नमः। ओं श्री इति శ్రీ శివ అష్టోత్తర శతనామావళి సమాప్తః. అందరికీ, మన యూట్యూబ్ ఫ్యామిలీ అందరికీ కార్తీక మాసం శుభాకాంక్షలు అందరికీ.